can start. Hare Krishna, everyone. We are learning Srimad Bhagavatam, important verses from different cantos. We are now in the 10th canto, and today we will commence from the shloka 10.2.36. All of you repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Na Namarupe Namarupe Guna Guna Janma Janma Karmabhihi Karmabhihi Nirupitavye Nirupitavye Tava Tava Tasya Tasya Chakshinaha Sakshinaha Manaha Manaha Vachobhyam Vachobhyam Anumeya Anumeya Vartmanaha Vartamanaha Deva Deva Kriyayam Kriyayam Pratiyanti Pratiyanti Atha Apihi. Apihi Na Namarupe Guna Janma Karmabhihi Na Namarupe Guna Janma Karmabhihi Nirupitavye Tava Tasya Sakshinaha Nirupitavye Tava Tasya Sakshinaha Mano Vachobhyam Anumeya Vartmanaha Mano Vachobhyam Anumeya Vartmanaha Devakriyayam Pratiyantyathapihi Devakriyayam Pratiyantyathapihi Na Nama Rupe Guna Janma Karmabhihi Nirupitavye Tava Tasya Sakshinaha Manovachabhyam Anumeya Vartmanaha Devakriyayam Pratiyantyathapihi Entire shloka. Na nama rupe guna janma karma bihi nirupitavye tavatasya sakshinaha manovachabhyam anumeya vartmanaha devakriyayam pratiyantyatapihi.
नामरूपे गुणजन्मकर्मभिः निरूपितव्ये साक्षिणः वचोपनुमेयवर्त्मनः देवक्रियायां प्रतियन्ताभिः O Lord, your transcendental name and form are not ascertained by those who merely speculate on the path of imagination. Your name, form, and attributes can be ascertained only through devotional service. Let us learn line by line in proper tune. न नाम रूपे गुण जन्म कर्म बिहि न नाम रूपे गुण जन्म कर्म बिहि निरूपितव्ये तव तस्य साक्षिणः निरूपितव्ये तव तस्य साक्षिणः वचोभ्याम् अनुमेय वर्त्मनः मनोवचोभ्याम् अनुमेय वर्त्मनः देवक्रियायां प्रतियन्त्यतापिः देवक्रियायां प्रतियन्त्यतापिः न नाम रूपे गुण जन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः न नाम रूपे गुण जन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेय वर्त्मनः देवक्रियायां प्रतियन्त्यतापिः मनोवचोभ्याम् अनुमेय वर्त्मनः देवक्रियायां प्रतियन्त्यतापिः Entire shloka. न नाम रूपे गुण जन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेय वर्त्मनः देवक्रियायां प्रतियन्त्यतापिः नामरूपे One more time. न नाम रूपे गुण जन्म कर्मभिः
निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेयवर्त्मनः देवक्रियायां प्रतियन्त्यतापिः नामरूपे गुणजन्मभिः निरूपितव्ये तस्य साक्षिणः अनुमेयवर्त्मनः देवक्रियायां. Next verse 10.2.37. Mataji, एकदम आगे गया. I am not able to scroll down. 37 श्लोका मुझे दिखाई नहीं दे रहा. हरे कृष्ण. हाँ, yes. I am sorry. ये अगर श्लोका दिखाई दे रहा है तो वर्ड नहीं दिख रहा है. I am very sorry. You have to take up little bit. Shranvan. Granan. Samsmarayan. Chintayan. Namani. Rupani. Mangalani. Te kriyashu. Yaha. Tvat charana. Aravindayoho. Avishta. Chetaha. Na bhavaya. Kalpate. Translation देख लेंगे. Even while engaged in various activities, devotees whose minds are completely absorbed at your lotus feet and who constantly hear, chant, contemplate, and cause others to remember your transcendental names and forms are always on the transcendental platform, and thus they can understand the Supreme Personality of Godhead. अभी हम लाइन बाय लाइन ट्यून में सीखेंगे. शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते
आविष्टचेतान भवाय कल्पते आविष्टचेतनानभवाय कल्पते 2 lines शृण्वन् शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते शृण्वन् गृहन् स्मरयं च चिन्तयन् नामानि रूपमङ्गलानि ते शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते शृण्वन् गृहन् चिन्तयन् नामानि रूपमङ्गलानि प्रियासु त्वच्चरणारविन्दयोः आविष्टचेतान भवाय कल्पते प्रियासु प्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेतान भवाय कल्पते पुरश्लोक शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेतान भवाय कल्पते शृण्वन् गृहन् स्मरयं च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते चेतन भावय कल्पते One more time. शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेतान भवाय कल्पते शृण्वन् कल्पते Next verse, chapter 8, Lord Krishna shows the universal form within his mouth. 10.8.4 Mahat Vichalanam Mahat Vichalanam Nirnam Gruhina Dina Chetasam Nishreyasaya Bhagavan Kalpate Na Anyata Kvachit. Translation: O my Lord, O great devotee, persons like you move from one place to another
not for their own interests, but for the sake of over-hearted grihasthas, householders. Otherwise, they have no interest in going from one place to another. Let us learn line by line. Mahad vichalanam nrinam महद्विचलनं गृहीणां दीनचेतसाम् गृहीणां दीनचेतसाम् दीनचेतसाम् निःश्रेयसाय भगवन् निःश्रेयसाय भगवन् भगवन् कल्पते नान्यथा क्वचित् कल्पते नायथाचित् Two lines. महद्विचलनं नृणां गृहीणां दीनचेतसाम् महद्विचलनं दीनचेतसाम् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् निःश्रेयसाय भगवन् कल्पते क्वचित् महद्विचलनं नृणां गृहीणां दीनचेतसाम् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् महद्विचलनं गृहीणां दीनचेतसाम् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित्. This shloka is in normal tune of Bhagavad Gita, Anushtup Chandas. Mahad vichalanam nrinam महद्विचलनं नृणाम् महद विचलनम नृणाम महद्विचलनं नृणाम् गृहीणाम दीन चेतसाम गृहीणां दीनचेतसाम् गृहीणाम दीन चेतसाम गृहीणां दीनचेतसाम् निःश्रेयसाय भगवन् निःश्रेयसाय भगवन् निःश्रेयसाय भगवन् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् कल्पते नान्यथा क्वचित् कल्पते नान्यथा क्वचित् कल्पते नान्यथा क्वचित् महद्विचलनं नृणां गृहीणां दीनचेतसाम् महद्विचलनं दीनचेतसाम् महद्विचलनं नृणां गृहीणां दीनचेतसाम् महद्विचलनं दीनचेतसाम् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् निःश्रेयसाय भगवन् नान्यथा क्वचित्. Third line, it is Bhagavan. Don't pronounce as Bhagavan. Okay. Now entire shloka. Mahad vichalanam nrinam grihinam dena chetasam nishreyasaya bhagavan kalpate nanyata kvachit.
महद्विचलनं नृणां हीनां दीनचेतसाम् निःश्रेयाय भगवन् भगवते नान्यथा यदा क्वचित् क्वचित् महद्विचलनं नृणां गृहिणां दीनचेतसां निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् महद्विचलनं नृणां हीनां दीनचेतसाम् यसाय भगवन् नान्यथा क्वचित् कल्पते नान्यथा क्वचित् Let us revise the shlokas learned today. I will be only chanting. All of you listen. 10.2.36 न नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्याम् अनुमेयवर्त्मनः देवक्रियायां प्रतियन्त्यतापिः 10.2.37 शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्तत्त्वच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते 10.8.4 महद्विचलनं नृणां गृहिणां दीनचेतसां निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् Repeat after me. Hare Krishna, Hare Krishna, हरे कृष्णा हरे कृष्ण Krishna Krishna, Hare Hare, कृष्ण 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 हरे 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 Hare Rama, Hare Rama, हरे राम हरे राम Rama Rama, Hare Hare, राम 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 हरे हरे